CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 29 12 पाठः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। अस्मिन् पृष्ठे बहूनि चित्राणि सन्ति। चित्रेषु मातापुत्रयोः संवादः वर्तते। मातः: अद्य तु अवकाशदिनम् अस्ति। अद्य अहं सम्पूर्णदिने विश्रामं करिष्यामि। माता: अवकाशः विद्यालयस्य अस्ति, न तु स्वाध्यायस्य। बहु आलस्यं करोषि। उत्तिष्ठ, परिश्रमं कुरु। पुत्रः वदति: अहम् उत्तीर्णः भविष्यामि। किम् अधिकेन परिश्रमेण? माता: यः परिश्रमं करोति सः एव जीवने सफलतां प्राप्नोति। परिश्रमः एव मनुष्यस्य मित्रमस्ति। आलस्यं तु शत्रुः एव अस्ति। पुत्रः: तत् कथं मातः? माता: यदि ज्ञातुम् इच्छसि तर्हि एतां कथां पठ। एकस्मिन् विशाले ग्रामे कश्चन भिक्षुकः आसीत्। यद्यपि सः उन्नतः, दृढकायः च युवकः आसीत्, तथापि सः भिक्षाटनं करोति स्म। मार्गे यः कोऽपि मिलति तं सः कथयति: कृपया भिक्षां यच्छतु, दरिद्राय दानं करोतु, पुण्यं प्राप्नोतु इति। केचन जनाः तस्मै धनं यच्छन्ति, केचन च तर्जयन्ति। चित्रे अयमेव भावः अस्ति। एकः रिपीट्। चित्रे बहवः जनाः सन्ति। एकः भिक्षुकः भिक्षाटनं करोति। अन्ये च स्वस्वकार्ये निमग्नाः सन्ति। अपरस्मिन् चित्रे भिक्षुकः एकं धनिकं भिक्षां याचते। एकदा तेन मार्गेण कश्चित् धनिकः आगच्छति। सः भिक्षुकः मनसि एव चिन्तयति: अहो मम भाग्यम्, अद्य अहं प्रभूतं धनं प्राप्नोमि इति। भिक्षुकः धनिकं वदति: आर्य, अहम् अतीव दरिद्रः अस्मि, कृपया दानं करोतु इति। धनिकः तं पृष्टवान्: त्वं किमिच्छसि? आर्य: अहं प्रभूतं धनम् इच्छामि इति सः सविनयम् उक्तवान्। पृष्ठसङ्ख्या 31 अत्र एकं चित्रमस्ति। चित्रे धनिकः भिक्षुकेण सह वार्तालापं करोति। तदा धनिकः वदति: अहं तुभ्यं 1000 रूप्यकाणि यच्छामि। त्वं मह्यं तव पादौ यच्छ। भिक्षुकः वदति: अहं मम पादौ तुभ्यं कथं ददामि? विना पादौ कथं वा चलामि? धनिकः वदति: अस्तु, त्वं 5,000 रूप्यकाणि स्वीकुरु, मह्यं तव हस्तौ यच्छ। भिक्षुकः वदति: हस्ताभ्यां विना अहं कथं भिक्षां स्वीकरोमि? एवमेव धनिकः सहस्राधिकैः रूप्यकैः तस्य अनेकानि शरीराङ्गानि क्रेतुम् इष्टवान्, किन्तु भिक्षुकः निराकृतवान्। एकं चित्रमस्ति। चित्रे धनिकः भिक्षुकं परिश्रमस्य महत्त्वम् अवबोधयति। तदा धनिकः उक्तवान्: पश्य मित्र, तव समीपे एव सहस्राधिकमूल्यकानि वस्तूनि सन्ति, तथापि किमर्थं त्वम् आत्मानं दुर्बलं मन्यसे? सौभाग्येन एव वयं मानवजन्म प्राप्तवन्तः। अस्य सफलतार्थं प्रयत्नं कुरु। इतः गच्छ, शुभं भवतु इति। अत्र एकं चित्रमस्ति। चित्रे प्रातः समयः अस्ति। एकः जनः द्विचक्रिकया मार्गे गच्छति। अन्ये जनाः स्वस्वकार्ये रताः सन्ति। भिक्षुकः भिक्षाटनं त्यक्त्वा परिश्रमं करोति। तस्मात् दिनात् भिक्षुकः भिक्षाटनं त्यक्त्वा
परिश्रमेण धनार्जनं कृत्वा सगौरवं जीवनयापनम् आरब्धवान्। अतः एव सज्जनाः वदन्ति आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्त्युद्यमसमो बन्धुः कृत्वायं नावसीदति। पृष्ठसङ्ख्या 32। चित्रे द्वौ बालकौ स्तः। तयोः हस्ते एकं स्फोरकपत्रमस्ति। अत्र श्लोकं लिखितमस्ति आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः न अस्ति उद्यमसमः बन्धुः कृत्वा यं न अवसीदति। अन्वयः आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः अस्ति, उद्यमसमः बन्धुः नास्ति, यं कृत्वा न अवसीदति। भावार्थः आलस्यं मनुष्याणां शरीरे स्थितः महान् शत्रुः अस्ति, यतो हि आलस्यस्य कारणात् कार्यं न सिद्ध्यति। एवमेव परिश्रमेण समानः बन्धुः अपि नास्ति, यतो हि परिश्रमं कृत्वा कोऽपि दुःखं न आप्नोति। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। दृढ़कायः दृढ़शरीरः दृढ़शरीरवाला अ पर्सन विथ स्ट्रॉन्ग बॉडी रिक्तस्थानं। भिक्षाटनं भिक्षार्थं भ्रमणं भीख के लिए घूमना। रोमिंग फॉर बेगिंग रिक्तस्थानं। प्रभूतं पर्याप्तं अथवा अधिकं ढेर सारा अ लॉट ऑफ रिक्तस्थानं। अतीव अत्यधिकं बहुत सारा एक्सेसिव रिक्तस्थानं। मह्यं मम कृते मुझे फॉर मी रिक्तस्थानं। शरीरांगानि शरीरस्य अंगानि शरीर के अंग बॉडी पार्ट्स रिक्तस्थानं। निराकृतवान् न स्वीकृतवान् अस्वीकार किया रिफ्यूज्ड रिक्तस्थानं। दुर्बलं बलहीनं निर्बल वीक रिक्तस्थानं। त्यक्त्वा त्यागं कृत्वा त्याग करके हैविंग लेफ्ट रिक्तस्थानं। नावसीदति दुखितः न भवति दुखी नहीं होता है। डज नॉट फील सैड रिक्तस्थानं। रिपीट रिक्तस्थानं आत्मना पूरयन्तु। पृष्ठ संख्या 33। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1 अधोलिखितानां प्रश्नानाम् एकपदेन उत्तराणि यच्छन्तु। क भिक्षुकः किं करोति स्म? ख कदाचित् तेन मार्गेण कः आगच्छति? ग भिक्षुकः धनिकात् किम् इच्छति? घ धनिकः भिक्षुकात् किं याचितवान्? ङ सौभाग्येन वयं किं प्राप्तवन्तः? प्रश्न संख्या 2 अधोलिखितानां प्रश्नानाम् उत्तराणि आम् अथवा न इति पदेन लिखन्तु। यथा ग्रामे कश्चन भिक्षुकः आसीत्। उदाहरणम् उत्तरम् आम्। क भिक्षुकः उन्नतः दृढकायः च आसीत् रिक्तस्थानं। ख जनाः तस्मै दण्डं यच्छन्ति रिक्तस्थानं। ग भिक्षुकः धनिकाय पादौ ददाति रिक्तस्थानं। ङ भिक्षुकः भिक्षाटनं त्यजति रिक्तस्थानं। रिक्तस्थानम् आत्मना पूरयन्तु। प्रश्न संख्या 3 अधोलिखितेषु वाक्येषु द्वितीयाविभक्तेः शब्दानां द्विवचने परिवर्तनं कृत्वा वाक्यानि लिखन्तु। यथा चन्द्रशेखरः लेखं लिखति। उदाहरणम् चन्द्रशेखरः लेखौ लिखति। क आपणिकः अङ्कनीं ददाति रिक्तस्थानं। ख मातामही कथां श्रावयति रिक्तस्थानं। ग सैनिकः मां रक्षति रिक्तस्थानं। घ कृष्णः कन्दुकं गृह्णाति रिक्तस्थानं। ङ
छात्रः श्लोकं पठति, रिक्तस्थानम् आत्मना पूरयन्तु। पृष्ठसङ्ख्या 34। प्रश्नसङ्ख्या 4। चित्रं दृष्ट्वा द्वितीयाविभक्तेः वाक्यानि रचयन्तु। चित्रे बालिकाः सन्ति, ताः सर्वाः विद्यालयं प्रति गच्छन्ति। बालिकाः रिक्तस्थानं गच्छन्ति। चित्रे एकः वृक्षः अस्ति, तस्मिन् केचन पक्षिणः सन्ति, फलानि अपि सन्ति, पक्षिणः फलानि खादन्ति। पक्षिणः रिक्तस्थानं खादन्ति। चित्रे एकः शिक्षकः अस्ति, सः पुस्तकं पाठयति, छात्रान् च पाठयति। शिक्षकः रिक्तस्थानं पाठयति। चित्रे एका नर्तकी अस्ति, सा मालां धरति, नर्तकी रिक्तस्थानं धरति। चित्रे द्वौ बालकौ स्तः, तौ पठतः, परस्परं वार्तालापं कुरुतः। अहं रिक्तस्थानं स्वीकरोमि। पृष्ठसङ्ख्या 35। प्रश्नसङ्ख्या 5। कोष्ठके विद्यमानानां शब्दानां द्वितीयाविभक्तेः एकवचनरूपेण सह वाक्यानि लिखन्तु। यथा भक्तः देव नमति। उदाहरणं भक्तः देवं नमति। क छात्राः कोष्ठकं ग्रन्थ पठन्ति, रिक्तस्थानं। ख बालकाः कोष्ठकं कथा लिखन्ति, रिक्तस्थानं। ग रमा कोष्ठकं लेखनी क्रीणाति, रिक्तस्थानं। घ शिक्षकः कोष्ठकम् अस्मत् पाठयति, रिक्तस्थानं। ङ अर्जुनः कोष्ठकं नदी पश्यति, रिक्तस्थानं। च पितामही कोष्ठकं रजनी आह्वयति, रिक्तस्थानं। छ अहं कोष्ठकं युष्मद् नमस्करोमि, रिक्तस्थानं। ज कृषकः कोष्ठकं क्षेत्र कर्षति, रिक्तस्थानं। झ पर्यटकः कोष्ठकं कन्याकुमारी गच्छति, रिक्तस्थानं। य चित्रकारः कोष्ठकं चित्र रचयति, रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्नसङ्ख्या 6। द्वितीयाविभक्तेः एकवचनशब्दानां बहुवचने परिवर्तनं कृत्वा वाक्यानि रचयन्तु। यथा वयं सुभाषितं वदामः। उदाहरणं वयं सुभाषितानि वदामः। क अरुणः दूरवाणीं नयति, रिक्तस्थानं। ख पिता लेखनीम् आनयति, रिक्तस्थानं। ग जननी पाकं पचति, रिक्तस्थानं। घ मातामहः मां बोधयति, रिक्तस्थानं। ङ अग्रजा त्वाम् आह्वयति, रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरणीयानि। पृष्ठसङ्ख्या 37। प्रश्नसङ्ख्या 7। अधः प्रदत्तं चित्रं दृष्ट्वा द्वितीयाविभक्तेः प्रयोगं कृत्वा 10 वाक्यानि रचयन्तु। एकं चित्रमस्ति, चित्रे स्वच्छः आकाशः अस्ति, एकः विद्यालयः वर्तते, विद्यालयं परितः वृक्षाः सन्ति, उद्यानमपि अस्ति, उद्याने बहवः बालकाः कन्दुकेन सह क्रीडन्ति, पादपानां चित्रमपि अस्ति, पादपेषु पुष्पाणि सन्ति, एकः गुरुः योगस्य अभ्यासं बालकान् कारयति, अपरत्र 2 बालिके स्वपरियोजनाकार्ये रते स्तः। अत्र एकं लघुचित्रमपि अस्ति, लघुचित्रे एका शिक्षिका बालकान् सङ्गणकं शिक्षयति। क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं, च रिक्तस्थानं, छ रिक्तस्थानं,
ज रिक्तस्थानं, झ रिक्तस्थानं, य रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरणीयानि। पृष्ठसङ्ख्या 37 योग्यताविस्तरः। संख्या 1। एतानि शब्दरूपाणि पठन्तु, अवगच्छन्तु, स्मरन्तु च। क अकारान्त पुल्लिङ्ग शब्दाः। तालिका विभक्तिः शब्दाः एकवचनं, द्विवचनं, बहुवचनं। द्वितीया विभक्तिः ग्राम, ग्रामं, ग्रामौ, ग्रामान्। भिक्षुक, भिक्षुकं, भिक्षुकौ, भिक्षुकान्। बालक, बालकं, बालकौ, बालकान्। ख आकारान्त स्त्रीलिङ्ग शब्दाः। द्वितीया विभक्तिः भिक्षा, भिक्षां, भिक्षे, भिक्षाः। माला, मालां, माले, मालाः। बालिका, बालिकां, बालिके, बालिकाः। तत्, तां, ते, ताः। ग ईकारान्त स्त्रीलिङ्ग शब्दाः। द्वितीया विभक्तिः नदी, नदीं, नद्यौ, नदीः। लेखनी, लेखनीं, लेखन्यौ, लेखनीः। भगिनी, भगिनीं, भगिन्यौ, भगिनीः। घ अकारान्त नपुंसकलिङ्ग शब्दाः। द्वितीया विभक्तिः फल, फलं, फले, फलानि। जल, जलं, जले, जलानि। गृह, गृहं, गृहे, गृहाणि। ङ सर्वनाम शब्दाः। द्वितीया विभक्तिः अस्मद्, मां, आवां, अस्मान्। युष्मद्, त्वां, युवां, युष्मान्। तद्, तं, तौ, तान्। एतद्, एतं, एतौ, एतान्। पृष्ठसङ्ख्या 38। संख्या 2। उदाहरणानुसारम् अधोलिखितानां पदानां द्वितीया विभक्तेः रूपाणि लिखन्तु, अवगच्छन्तु च। तालिका युवकः, युवकम्। आसन्दः रिक्तस्थानं। धनिकौ रिक्तस्थानं। पादाः रिक्तस्थानं। गोलदीपौ रिक्तस्थानं। हस्तः रिक्तस्थानं। अहं रिक्तस्थानं। युवां रिक्तस्थानं। तालिका यथा भिक्षा, भिक्षां। पूजा रिक्तस्थानं। कविते रिक्तस्थानं। नासिका रिक्तस्थानं। पत्रिकाः रिक्तस्थानं। पेटिका रिक्तस्थानं। यूयं रिक्तस्थानं। आवां रिक्तस्थानं। तालिका नदी यथा नदीं। लेखनी रिक्तस्थानं। जननी रिक्तस्थानं। कर्तरी रिक्तस्थानं। अङ्कन्यौ रिक्तस्थानं। सम्मार्जन्यः रिक्तस्थानं। द्रोणी रिक्तस्थानं। भगिनी रिक्तस्थानं। तालिका धनं यथा धनं। नगरं रिक्तस्थानं। पुष्पे रिक्तस्थानं। पुष्पाणि रिक्तस्थानं। पुस्तकानि रिक्तस्थानं। वनानि रिक्तस्थानं। त्वं रिक्तस्थानं। सः रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। संख्या 3। अधोलिखितान् श्लोकान् पठन्तु, अवगच्छन्तु, स्मरन्तु च। विना वेदं, विना गीतां, विना रामायणीं कथां, विना कविं कालिदासं, भारतं भारतं न हि। भावार्थः वेदं विना, गीतां विना, रामायणीं कथां विना, कालिदासं विना च भारतं भारतं न हि भवति। अर्थात् भारतस्य वास्तविकं स्वरूपं वेदे, गीतायां, रामायणे, कालिदासस्य काव्येषु च द्रष्टुं शक्यते। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यः स्मरेन्नित्यं दुःस्वप्नस्तस्य नश्यति। भावार्थः यः नित्यं शयनकाले रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं च स्मरति तस्य दुःस्वप्नं नश्यते।
पृष्ठसङ्ख्या 39 गतिविधिः कार्यं भाषाक्रीडा बालकाः गणद्वये विभजनीयाः। शिक्षकः प्रथमाविभक्त्यन्तं कमपि शब्दं वदति। प्रथमगणस्य कश्चन छात्रः तस्य एव शब्दस्य द्वितीयाविभक्तेः एकवचनरूपं वदेत्। ततश्च द्वितीयगणस्य कश्चन छात्रः तस्यैव पदस्य बहुवचनरूपं वदेत्। यस्य गणस्य छात्राः शुद्धं पदं वदन्ति तस्मै गणाय शिक्षकः अङ्कान् यच्छेत्। एवमेव द्वितीयाविभक्तेः वाक्यनिर्माणस्य क्रीडा अपि भवितुम् अर्हति। परियोजना कार्यम् प्रश्नसङ्ख्या 1 पाठे दर्शितानां चित्राणाम् अनुसारं द्वितीयाविभक्तेः प्रयोगं कृत्वा 10 वाक्यानि रचयन्तु। प्रश्नसङ्ख्या 2 द्वितीयाविभक्तेः आधारेण स्वदिनचर्यायाः विषये 10 वाक्यानि लिखन्तु। प्रश्नसङ्ख्या 3 किं भवन्तः एवरेस्ट् पर्वतारोहिणीम् अरुणिमा सिन्हां जानन्ति? तस्याः विषये शोधं कृत्वा स्वभाषया 10 वाक्यैः निबन्धं लिखन्तु। 12 पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चञ्चल कुमारी, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।